everyone. I will just say a couple of things before the start of the play. Tonight we will be performing the Mritchakatikam, or the Little Play Card. It's wonderful to see you here tonight. I can't really see many people at the moment, but I will just say what the play is about very briefly, and for the rest you can find everything in your programs as well. So this play is from just about the 5th century, from northern India, and it's in Sanskrit and Prakrit. Now, Sanskrit used to be, and to some extent still is, the learned language of India. That's where Latin is for Europe. And Prakrit used to be, at a certain stage of development of the language spoken by the common people. Actually, Prakrit was multiple languages. We just use an umbrella term to refer to all of them, and we're not really sure that the common people really spoke it. What we know is that they became the literary representation of spoken language in Sanskrit plays. Now, this means that this play is a multilingual play. We have several languages spoken, namely Sanskrit, which is spoken by the highest characters in a way, and the various Prakrits. Prakrit and Sanskrit would have been understood by the audience at the time of the original performance of the play, but nowadays, obviously, you can refer to the subtitles. Now, the original play would have been very, very, very long. We're talking, by my estimations at least, about 6 hours in length or so. And I hope you will come to agree with us that our efforts in abridging the play and removing as much as possible whilst maintaining the original plot intact and bringing it down to a mere 2.5 hours was probably for your benefit as well as for us. Now, the play has been translated into English as well, and this translation, one of the translations that we'll be using is the translation by the Clay Sanskrit series, translated by one of our actors, Professor Divakar Acharya, who is also teaching Sanskrit at Oxford at the moment. So you'll be finding it in our subtitles, and please refer to it if you wish to read the whole play in translation after having watched it tonight. Now, without much further ado, please enjoy your seats and let the play begin. Aryanka Granthi Bandha Dvigunita Bhujaga Shlesha Samvita Dano Anta Pranavarodha Vyuparata Sakala Jnana Ruddhendriyasya Atmanyatmanameva Vyapagata Karanam Pashyatas Drushtya Shambhurva Patu Shunye Kshanagaditalaya Brahmalagna Samadhi Apicha Patu Vonila Kanthasya Kantha Shyamam Budopama Gauri Bhujalata Yatra Vidyullekhe Varajate Alamanena Parishat Kutuhala Vimardhakarina Parishramena Evamaham Arya Mishran Pranipatya Vijnapayami Yadidam Vayam Mritchakatikam Nama Prakaranam Prayoktum Vyavasitah Etat Kavih Kila Dviradindragatishcha Koranitra Paripurnendumukha Suvigrahascha Dvijamukhyatamah Kavirbabhuva Pratita Shudraka Ityagadha Sattva Asyam Chatat Kritau Avanti Puryam Dvijasarthavaho Yuvadaridra Kila Charudatta Gunanurakta Ganika Chayasya Vasanta Shobheva Vasanta Sena Tayoridam Satsuratotsavashrayam
नयप्रचारं व्यवहारदुष्टतां खलस्वभावं भवितव्यतं तथा चकार सर्वं किल शूद्रको नृपः। अये शून्येयमस्मत्सङ्गीतशाला अनुगता कुशीलता भविष्यन्ति। ज्ञातं शून्यमपुत्रस्य गृहं चिरशून्यं नास्ति अस्य सन्मित्रम् मूर्खस्य दिशः शून्या सर्वं शून्यं दरिद्रस्य कृतं च सङ्गीतकं मया अनेन चिरसङ्गीतोपासनेन ग्रीष्मसमये प्रचण्डदिनकिरकिरणोच्छुष्ट पुष्करबीजमिव प्रचलिततारके क्षुधा ममक्षिणी खटखटायेते तद्यावत् गृहिणीमाहूय जानामि अस्ति किमपि प्रातरश्यो न वेति। तेषोऽस्मि भोः कार्यवशात् प्रयोगवशात् च प्राकृतभाषी संवृत्तः अविदाविद भोः अनेन चीरसङ्गीतोपासनेन सुखपोखरणालाय व्यामे बुभुक्षाय मिलानाय अंगाय ता कुटुम्बिनीं सद्दव्य जानामि अत्ति किमपि कुटुम्बिन्ये ववाहितं न वेत्ति। होदु गच्छामि। एदं तं ब्रह्माणं गेहं ता एथ अविसाम् इमानहे इन्नुक्कोयेसो नाम्या संव्यानां वट्टनि ता कुटुम्बिन्ये सद्दव्य परमत्थं जानिस्सम् अज्जे इदो दाव अज्जा यांगे अज्जे साधंदे आनवेदु अज्जो कोनियोनु चित्यदुत्ति अज्जे अत्तिकिंतियं हाणंगेहे असिदव्वं नवित्ति अज्जा सदमत्ति अज्जे तिंकिमत्ति तंजदा गुदोदनं कियं दयं तंदुरानिम अत्ताबब अज्जेन रसानं सदमत्ति एवं देवा आससिनि अज्जे सच्चां जेगा सर्वमत्ति आदु परिहससि परिहसिसं दादा अज्जा अति अवने अनज्जे वासा चित्तिसनि अभागमिस्सि दाणि महा वरण्डलंबुव्य दूरमुखिव्य पाडिदो मरिसेदु अज्जो परिहासु कुमाई कदो आजे मेदं नवम्य संव्यानां वट्टनि अज्जा उडवासु गहिदो नामधेयो वासो अहिरुवा बदिनाना अज्जे इहलोयो आदु पारलोयो अज्जा पारलोयो बेक्खान्तु अज्जमिस्सा अनेन भत्तपरिवरेण पारलोयो भत्तान्ने सीयति अज्जा पसीदा तु मंजे वजमंतरे पिपत्ता भविष्यसि उभवस्तांसि अज्जे उठेहि कधेहि एठववासे येन कज्जम् अम्हारि सज्जन जुगेन गमनेन उवनिमन्ति देन अम्हारि सज्जन जुगं बम्हणं वणिमन्तेनि गच्छतु अज्जा जम अज्जो आनवेदि ब्राह्मणमुपरि मन्त्रयतु भवान् यावृतवेदानीमहम् अथवा मयपि मैत्रेयेण परस्या मन्त्रनखानि प्रेषितव्यानि अवस्थेतु नरसि यो नामहं तत्र भवतश्चारुदत्तस्य हृद्याहोरात्रं प्रयत्नसिद्धैरुद्गारसुरभि गान्धिबीर्मुदकैर्वसितो स इदानीमहं तस्य दरिद्रतया यत्र तत्र चरित्वा गृहपराविता एवावसन् निर्मितमत्र गच्छामि ईशानी चारुदत्त तद्यावत् साम्प्रतमुपशक्तामि या साम्बलिः सपदि मग्रहदेहालीन हंसैश्च सरसागरैश्च विलुप्तपूर्वः तास्वेव सम्प्रति विरुद्रुणाङ्कुरासु बीजाञ्जलिः पतति क्षिप्तमुखवलीदः
सखे सर्वकाल मित्रं मैत्रेय प्राप्तः सखे स्वागतम् चारुदत्त तद् यावत् साम्प्रतम् उपविशामि स्वस्ति भवते वर्धतां भवान् वयस्य सुखं हि दुःखानि अनुभूय शोभते कनन्दकरेष्विवदीपदर्शनं सुखातु याति नरो दरिद्रतां वृथा शरीरेण मृथा स जीवति भवस्य मारणात् दारिद्र्यात् वा कथयते रोचते वयस्य दारिद्र्यान् मरणाद् वा मरणं मम रोचते न दारिद्र्यम् अल्पक्लेशं मरणं दारिद्र्यम् अनन्तकं दुःखम् भवस्य तमेव अर्धकाल्यवर्गं स्मृत्वालं सम्पतित्वा वयस्य दारिद्र्यं हि पुरुषस्य निवासश्चिन्ताया परिपरिभवैरमपराम् जुगुप्सा मित्राणां स्वजनजनविद्वेषकारणम् वानं गन्तुं भूतिर्भवति च कलत्रात् परिभवो हृदि स शोकाग्निर्न च दहति संतापयति च तत्कृतो मया गृहं देवताभ्यो बलिं त्वम् अगच्छ त्वम् अपि चतुष्पथे मातृभ्यो बलिमुपहर भोः निगमिष्यामि अन्य कोऽपि प्रयोजत्ताम् मम पुनः ब्राह्मणस्य सर्वमेव विपरीतं परिणामत्या दर्शकथेव छाया त्वमथो दक्षिणा दक्षिणथो वाम अन्य चैतस्य प्रदोष विलायिक राजमार्गे गणिक विठ चेट राजवल्लभश्च पुरुष संसरन्ति तस्मान् मण्डूकलुब्धस्य काल सर्पस्य मूषिकीव विमुखपतितो वद्य इदानीं भविष्यामि त्वामेव उपविष्ट किं करिष्यसि भवतु तिष्ठ तावत् अहं समाधिं निवेदयामि भवती वसन्तसेने तिष्ठ तिष्ठ किं त्वं भयेन परिवर्तितसौकुमार्या नृत्यप्रयोग विशदौ चरणौ क्षिपन्ति उद्विग्नचञ्चलकटाक्षविसृष्टदृष्टिर्व्याधानुसारसहिताहरिद्वयास्ति चित्तवसन्तशेने चित्ता दिङ्याचिधावकि पराकि पक्खलन्ति वाशुपशीरणमलिष्यति चिष्टदावा कामेन दज्जति हुमे हरके तवक्ति अङ्गाललाशि पर्येव्यमंसखण्डे अजुए चिट्टा चिट्टा उत्थाशिता गच्छन्ति कामे सम्पुण्यपुच्छाय गन्धमोरी ओ भक्तये शाम्यभस्तकामे वने गते कुक्कुरशान्तदेवता मम मानमनङ्गं मम्मठं वर्धन्ति निश्याशानके मे निद्रां पक्षिवन्ति पशरशिभाभीरा उक्पक्षिवन्ति खलन्ति मम वशमनुजारा रावणस्येव कुन्ति भावे भावे मनुष्ये मनुष्ये नवेतव्यं नवेतव्यं भावे भावे मूर्ख परिजनो अन्विष्यते कथम् इत्यामदेश्य अथ किम् इत्यानं शतं मालेमि शूले हगे Hati-hati kadang peribantu Mariano. Ektamaya pasang jigarakidabo. विलव विलव वसन्तशीने बल्लवां वा परमदिकं वा शब्दं वा वसन्तमाशं तुमां महिषालयन्ति हे पठितायिष्यति नम्पेख अशी शुतिखे बलिदेयमस्तके कप्पे मशीशम् उदमालयमवा अलं तवेदेन पलायिदेन मुमुखुजे हो दिनशे खुजियति Aja, abalakuha. अतएव ध्रियसे अजय जीवा मारियसि Kadang
Anuno visce bamu padidi. Bodu, e bamdava. Aja, imadu kinni, alankarananta kiyani. शान्तं पापं भवति वसन्तसेने न पुष्पमोषम् अर्हत्युद्दानलता तत्कृतम् अलङ्करणे Takin kodani. Hagge, Pavala Pulishe Manushe, Vasudevake, Kamailavve. Santam, averia, naggiamantesi. वसन्तसेने एतद् वेषभाषविरुद्धम् अविहितम् अवत्य पश्य वाप्यां स्नाति विचक्षणो द्विजवरो मूर्खोऽपि वर्णाधम फुल्लां नाम्यति वायसोऽपि हि लतां यानामिता बर्हिणा ब्रह्म क्षत्र विशस्तरन्ति च यया नावातयैवेतरि त्वं वापीव लतेव नौरिव जनं वेश्यासि सर्वं भज Gunokku anura assakaranam, una balakaro. Bhave, Shagabhadashi. Kamadeva Janudjanadupahudi. Taha Dalita Chalugataha Nata. Namanka Medi. Vamadota Shagalam. Ta. Jadha Esha. Attano Hashtado. Naparibanchari. Adha Kaledu Bhave. किं वामतस्तस्य सार्थभाष्य गृहं Vamadota Shageham. Amma he, bamadu tashagem tia varajantina vidujanina vakitam jina che sankanam pavida. Bhave. Balieku anda ale. Mashalashi. Pavistavia Mashiguria. Panasta Devadishandiva Shantashirya. बलवान् खलु एष अन्धकारः वर्षति वतमोङ्गानि वर्षति व्यञ्जनं नव असत्पुरुषसेवेव दृष्टिर्विफलतां गता अन्वेष्यताम् Bhave. Aneshami Vashantashirya. अन्वेष्यामि अस्ति किञ्चित् चिह्नं यद् उपलक्ष्यसि Bhave. Kincine. भूषणशब्दं माल्यगन्धं वा Shuvatam Pekami Bhushan. Nashe Andhala Pulidae Nashaena. Shuvatam Pekami Bhushan. Sudan gahidan Anesha, no. Ammo, itti paramari sessuidan, pakkaduaram kuedan. Janami asamjoina gehasya samudan pakkaduaram. Ayasya samapta japosmi. Gaccia. Matravayo bhalim upahara. Mordam Shyami. Dik kashtam. Daridriyat purushasya bandhavajano vakyena samtishtate susnehta vimukhi bhavanti suhrida spari bhavanti apadaha sattvam rasamupaitti shila shashina kanhi parimlayate papam karma chayat parayyapi kritam tattasya sambhavyate. भो वयस्य यदि मया गन्तव्यं तदेशापि मम सहायिनी रदविक भवतु Ranike, रदविके प्राणमणि प्रदीपं च निष्क्रामकं पक्षद्वारकं करोमि Manabu vatti nimittam me avaudam pakkaduaram. Tajava pavisami. Hatti katam padivo. Maitreya, kimetat? अपावृत पक्षद्वारकेण पिण्डीभूतेन वातेन निर्वापित प्रदीपः भवति रदविके निष्क्रामकं पक्षद्वारकेण अप्याभ्यन्तरात् चतुष्षालात् बलिं प्रज्वालयच्छामि Bhave. Aneshami Vashantashirya.
अन्वेषयामः अन्वेषतु अन्वेष्यतु अन्वेषताम् भावे भावे गहिदा गहिदा वसन्तचेरा मूर्ख नन्ना भावे एन्ति तुमं पिचित्ता अग्गे अन्वेष्यामि अन्वेषताम् भावे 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 अन्वे गहिदा गहिदा वसन्तचेरा अष्टके चेति हगे अरे चेरे तुमं पिएन्ति चित्ता ಇದು ಭಾವೆ ಇದು ಚೇರೆ ಭಾವೆ ಚೇರೆ ಚೇರೆ ಭಾವೆ ತ ತುಮಂಪಿ ಎಂತೆ ಚಿಟ್ಟ ಗೋದು ಸಂಪದಂ ಜೀವ ಅನ್ವೇಷಾಮಿ ಅಶಾಂತ ಶೇಣಿಯಂ ದಾ ಹಹ ಸಂಪದಂ ಗಹಿದಾ ಗಹಿದಾ ವಸಂತ ಶೇಣ ಅಂಧ ಆಲೆ ಪರಾಂತಿ एष हस्तेन शोइदा मल अज्ञ हस्तकेस्ते घरामिता चाणक्येन वदो वदी एषासि वयसोदर्पा कुलपुत्रानुसारी केशेषु सेवितव्येषु कुसुमाढ्येषु कर्षिता एषा शिवाशु शिलशीग्रहीदा केशेषु बालेषु शिलोलुहेषु अकोश विकोश लबाहि चण्डं शम्भुं शिवं शङ्कलमीशलं वा कालेनाद अन्येव स्वसंयोगः भावे भावे यथा दाशलपरिलुद्धाय मज्जालीये परिशलिवन्ते होति तथा दाशिये दिये शलपरिवर्ते करे अहम् अहो स्वरपरिवर्तः कृतः अहो चित्रम् हाँ दोषमनु मरुतेन वशबन्धोपनितस्येव जागलस्य हृदयं प्रबुधायते प्रदीप कोरलेखे अजमित्य पिकवे पर्याव युक्तं विदं सादृशं विदं यदा यच्चारुदत्तस्य दरिद्रतया सामृतं परपुरुषकेयं प्रवेशन्ते अजमित्य पिकवे पर्याव तव परिभाव अथवा स्म नम तुम्हारं जीव एष बलात्कार अदेव सत्यं सत्यम वधावत् वा स्वयेः कुक्कुरोऽपि तावत् छन्दो भवति पुराणं ब्राह्मणा तदेतेन स्मादृश प्रभागदेय कुटिलेन दण्डकष्टेन तुष्टस्येव तुष्कवणिकस्य मस्तकं ते भारहि कुटिलशावे महाब्राह्मण मर्षय मर्षय मैत्रेय नात्र एष अपराधः इति अत्र खलु एष अपराधः इति अरे रे राजशालक संस्थानक दुर्जुन दुर्मनुष्य युक्तं विदां यद्यपि नाम तत्र भवान् आर्य चारुदत्त तत्किं तस्य गुणैर्नलङ्कृत उज्जयिनी यदि तस्य गृहं प्रविश्य उपमर्द पृच्छनसेन क्रियते महाब्राह्मण मर्षय मर्षय अन्यजनसङ्ख्यया कृतमेतत् न दर्पात् एतत् सर्वम् आर्य चारुदत्ताय नाख्यास्यतु भवतु गच्छामि भावे भावे कदा शक्यकण्डे भावे भावम् अले काकपदशी किमस्तके वित्तमरुका ओविश उवेष्ट एव केन कृतं तेन अले ले उठे उठस्यां कदा पुनरपि दैवमनुकूलं भविष्यति ले लोदा केन दुर्गत्या ले हश हशिष्यामः कदा पुनरपि हृद्यार्य चारुदत्तस्य अरे दुष्टबडुका भणेशिमवानेन तन्दलित चारुदत्त एषा शशिवण्ण शहिलण्ण नवदादंशनोत्थित शुद्धदलीव वसन्तसेना नाम गर्या दाल्य नामदेवार्जुनादो तुहानलत्त अम्हेहि मलकालानु नियमाः तुहगेह भविष्य जायशां देव चन्धाव्ययेनं समपेशि तदो मवहारं विना नहुन्निजातमानाः
मैं पीडी हुविष्य आदो आणि जादमानाः मलनान्तिके वेले हुविष्यति नम्पेख पश्चालुकागो छदलित्तवेण्टा शाके अशुखे तलिदेहुमंशे भक्ते अहेमान्त्यलक्ति सिद्धे लीने उबेले नहु होदि पूजी श्योस्तु काम बने लहुअम बने तथा बनेहि तदा हग्गे अत्तनकेलिकाये पाषादबालग्ग पदोलिकाये उपविष्टे शुनामि अन्नधादि बनेहि कवित्तकपित्तकुडियं वियमष्टान्ते मडमडायिषम् गणेशं Tiene. Este cambio de भागे आप इतना केली आता हाँ वक्कमहा भवती रदनिके खलु ते मानस्तत्रभूतश्चारुसत्तस्य निवेदितविह दोर्गत्य पीडितस्य मन्यति खलु तर पीड भविष्यति अजमित्य रदन्याखो अहं तञ्जद्महे ह्यवमिदहम् रदानिके मारुत अभिलाषी प्रदोष समया शीत अर्थो रोहसेना तथा प्रवेश्यताम अभ्यंतरमया अनेन प्रवरकेन चादायैनम् Katam, परिणतिमम अवगच्छति ननु रदानिके रोहसेनं गृहीत्वा अभ्यंतरं प्रविश मंगभाइनी को अहं तुम्हें अभ्यन्तरासा ननु प्रतिवचनमपि नास्ति Oh, इयं सरदनिका इयं सरलरदानिका इयं पराका अविज्ञातवसक्तेन दूषिता मम वाससा नमोऽस्तिदा चादित्ता शरदभ्रेण चन्द्राले इव दृश्यते अथवा न युक्तं परकलत्र दर्शनम् भो आलम परगलात्र दर्शन शंकया केशवसंत सेना कामदेवायतनो यान भवन्तमनुरक्ता अये प्रिये वसन्तसेना भो वैसे यया मे जनिता कामक्षीणे विभावविस्तरे क्रोधः कुपुरुषास्येव स्वागत्रेष्वेव सीदति भो वैसे यशकुल राजशाल भरति किम् एष सा सुवर्ण सा हिरण्यनव नाटक दर्शन था सूत्रधारी एव वसंत सेन नाम गणिका दारिका कामदेवायंतर उद्यान करति त्वम अनुरक्त अस्मभिः बलात्कारणीयमान तब गए हम प्रविष्टा बलकालनुनियमनित्यजं सक्षमलाङ्किदानि देहि मकरेहि तदीयताम वसंत सेना अज्ञोसा भवतीं वसन्तसेने अनेन अविज्ञात अपरिज्ञात परिजन उपचरेण अपराधोऽस्मि शिरसा भवतीम् अनुनयामि एदिना अनुचित भूमिकारोहणेन अवरज्जः अज्जं सीसेन पदम्य प्रसादेनि अज्ज जयि एवं अनुगिर्जा अहम् अज्जस ता इच्छे अहम् इमम् अलङ्कारम् अज्जस्य गेहे निखिलम् अलङ्कारस्य निमित्तम् एते पाद अनुसरन्ति न योग्यम् इदं गृहं न्यासस्य अज्ज अलियम् पुरुषेषु नास निखिलयन्ति न उनगेहेषु मैत्रेय गृह्यताम् अयम् अलङ्कारः अनुग्रहितान्ते स्वस्ति भिन्मूर्खा न्यासः खल्वस्ति यद्येवं मुदचौरे यथा अचिरेणैव कालेन एष अस्माकं विन्यासः निर्यातयिष्ये अज्ज अहम् इच्छे इमिना अज्जेन अनुगच्छिजन्ति सकं गेहं गन्तुम् मैत्रेय अत्र भवतीम् अनुगच्छ वामेवायतं गलांस गामनि मृगचरि राजहंस इव शोभसे अहं पुनः ब्राह्मण यत्र तत्र च सुस्पतुपणिता उपहार कुक्कुरैरिव खाद्यमानो विभत्स्ये एवं भवतु स्वयम् एव अनुगच्छामि
प्रभवति मैत्रेय सुवर्णबन्धं रक्षितव्यं त्वया रात्रौ वर्धमानकेन अपि दिवा भगवान् स्नापयति
शुष्टु खल्वाद्य आर्य अविस्मृतया गीतां वीणाहीनाम् असमुद्रोतितां रत्नम् कुतः उत्कण्ठितस्य ऋगुणवयस्य संकेतके चिरयति प्रवरो विनोदः संस्थापना प्रियताम रातुराणां रक्तस्य रागा परिवृद्धिकरा प्रमोदः Oi, Grungita. अहो शुष्टु खल्वाद्य गीतम् आर्य विस्मृतया भवयस्य मम तावत् भावे हास्यं जयते स्त्री संस्कृतं पठन्त्या मनुष्येण शकाक्लिङ्गाय स्त्री संस्कृतं पठन्ति दात्तनवनस्यैव दृष्ट्यैरधिकं सौ सौ शब्दं करोति मनुष्योऽपि काकलिङ्गाय शुष्कसुमनो दाम वेष्टितो मन्त्रं जपन् दृढं मेण रोचते अहो शुष्टु खल्वाद्य अविस्मृतया गीताम् इदमस्माकं नेहम् अभिनिद्राति भवान् अथवा यं हि निद्रा नयनावलम्बिनी ललाटदेशादुपसर्पते माम् आदृश्य रूपा चपलाजरेवया सत्वं ह्रासम् उपैति वर्धते तत्स्वपिव वृक्षवाटिका परिसरे सन्धिं कृत्वा तव ष्टोऽस्मि मध्यमः तद्यावदिदानीं चतुशालकमपि दूषयामि ओ रामं नीचमिदावरन्तु पुरुषः स्वप्ने च यद्बाधते विश्वस्तेषु च वञ्चना परिभवश्चौर्यं न शौर्यं तत् स्वाधीनावचनीयतापि हि वरान् बन्धो न शिवाञ्जलिः मार्गो ह्येष नरेन्द्रसप्तिकवधे पूर्वां कृतो द्रावणिना तत्कस्मिन्नुद्देशे सन्धिमुत्पादयामि समाप्तोऽयं सन्धिः भवतु प्रविशामि अथवा न तावत् प्रविशामि प्रतिपुरुषं निवेशयामि आइए न कश्चित् नमः कार्तिकेयाय आइए पुरुषद्वयं सूक्तम् एवं भवतु परीक्षे किं लक्ष्यसूक्तम् उत परमार्थसूक्तेन सूक्तम् इदं द्वयम् आइए परमार्थसूक्तेन अनेन भवितव्यम् तथा हि विश्वासोऽस्य न शङ्किता सुविशदस्तुल्यन्तरं वर्तते दृष्टिर्गाढनिमीलिता न विकला नाभ्यन्तरे चञ्चला गात्रं स्रस्तशरीरं सन्धिशिथिलं शय्याप्रमाणादिकं दीपं चापि न मार्शयेरभिमुखं स्याल्लक्ष्यसूक्तं यदि भवनप्रत्ययात् प्रविष्टोऽस्मि तत् किं परमार्थदरिद्रोऽयम् उत्तराजभयाचारभयाद्वा भूमिष्ठं द्रव्यं दा तन्ममापि नाम शर्वीरकस्य भूमिष्ठं द्रव्यं भवतु बीजं प्रक्षिपामि निक्षिप्तं बीजं न क्वचित् स्फारि भवति आइए परमार्थदरिद्रोऽयं भवतु गच्छामि भोवयस्या सन्धीर्विदृश्यते चौरमिव पश्यामि
तद्गृह्णातु भवान् तत् सुवर्णभाण्डम् किं खल्वयमेहमा प्रविष्टं ज्ञात्वा दरिद्रोऽस्मीत्युभासते तत् किं व्यापारयामि उत्तलगुत्वात् उत्स्वप्नायते अय्ये जहाजदस्नानशाटिनिबधां दीपप्रभायोदीपितां सत्यमेवैतदलङ्कारनभाण्डं भवतु गृह्णामि अथवा न युक्तं तुल्यावस्थम्ब कुलपुत्रजनं पीडयितुं भवतु गच्छामि भोवयस्य शमितोऽसि गो ब्राह्मणोकं याय सुवर्णभाण्डं अनद्रमणीया भगवती गोकाम्या ब्राह्मणकाम्या तगृह्णामि इदानीं विक्रीतपन्य इव वने अहं स्वप्स्यामि सुखम् महाब्राह्मण स्वप्तिः वर्षशतम् कष्टमेव मदनिका कनिकार्थे ब्राह्मणकुलं तमसि पातितम् अथवात्मा पातितम् तद्यावन् निष्क्रयणार्थि मदनिकाया वसन्तसेनागृहं गच्छामि अय्ये परशब्दैव भवतु स्तम्भो भूत्वा तिष्ठामि हद्दी हद्दी बाहेर द्वारा सालाय पसतो वध माणो सोवी अथन दीसे भोदू अजमितम गदुव सद्यावेनी अजमित्य कथां स्त्री भवतु गच्छामि हद्दी हद्दी अस्माकं गेहे सन्धि कपिय चोरो निकमति अजमित्य उठेहि अस्माकं गेहे सन्धि कपिय चोरो निकन्तु दासपुत्र किं पडसि चोरं करते स्वासं दीर्घश्रान्त किं पडसि द्वितीयं द्वार उडगति अलम परिहासेन किं न विकसेन उदिष्टा स्वागेन सत्यं चोरं भो भवतु अलं परिहासेन परिहासप्रेक्षितं भवान् कस्मिन् देशे भो एषः अहो दर्शनीयोऽयं कस्मिन् कथा कर्मणि कुशलता तथा सुहृद्यः किम् आसौ कथयिष्यति तपस्वी सर्तवाह सुतस्य गृहं प्रविश्य किं न चिन्मया समसादितुम् इति कुत्र सुवर्णभाण्डं भोगयस्य सर्वकालं भणसि मूर्खो मैत्रेयो अभाण्डितो मैत्रेयो इति सृष्टुमाया तत् सुवर्णभाण्डं भवतो हस्ते समर्पयथात् अन्यथा दासीपुत्रेण अपहृतं भवेत् वयस्य दिष्ट्या ते प्रियं निवेदयामि किं नपहृतं हृतं तथापि किं प्रियम् वयस्य कृतो गतः न्यासः कथं समझाव अजदुदाय सद्यावेमी न्यासः सच्चम् अवत्कुनसंवाजौतो अजमितेन सह वाटिनी सच्चम तम जोसो व्यस्त जनकेरको अलंकारो सो अवहदो समस्त सद्वचनुता हंजे किमनासि अरिकल शरीरो अजौतो अजमितेन सह वरन्दानिं सो शरीरेण परिकदो नौनचरितेन संपदम् उच्चैन्ये जनुमन्तैस्सदि दालिदाय अजौतेन जव इति समकच्चमनुचित्तिदन्ति यं च मे एकमानुगारलब्ध
नावलीचित्तरी हंजे अजंत्याम दावा सदावेगी क्षमा जानेगी अजमित्य ऐसा चिट्ठी बसो स्वस्ति भवति अजा वंदनम अजा पुरत्याम होहि एषो भवति समृद्धोऽस्मि मुखपुरस्ताम् अजा हदिच्छैमा स्वस्ति गमिष्यामि प्रियवयस्याय निवेदयामि अजा मखुमाम लजावेगी ओ महानुभावः ये चिरयति मैत्रेय मा वैक्लव्यात् अनर्थं कुर्यात् एषोऽस्मि गृहाणैकम् किमेतत् यत् सदृशद्वारसङ्ग्रहस्य फलम् अहो मां ब्रह्मणि अनुकम्पते अथ किम् अस्मि दरिद्रः भो दरिद्र किमर्थं मन्यते अहो वयस्य भवतु गच्छामि मया खलु मदनिकाया कृते साहसमनुष्ठितम् इदं वसन्तसेनाय बृहत् तद्यावत्तवशात् क्व नु मदनिका मया द्रष्टव्या अयि या मदनिका मरणमपि गुणैर्विशेषयन्ति गतिरिव मूर्तिमती विभाति येयम् मम हृदयमनङ्गवाहितप्तं वृषमिव चन्दनशीतलं करोति मदनिके कथं सविला साधं दे कहीं तुम कथयिष्यामि Cerari Madaniata che non cos'ha. Kadda isakina di puri sakina saha mantanti cittadi. Jagda adisini daini chaditi api bandigia. Idam ni jadi. Tatata che ni isu sojano idam ichage buji samkadu. Da ramadu maka sabi di cedo bodo. Naku sandali sam. सविला कभी किन्ने दाम ससंको भी अलग किया सी ये त्वां किञ्चित् रहस्यं तद्विविक्तमिदम् अभयं kadda paramahasam danasmisam. मदनिके किं वसन्तसेना मोक्षयति त्वां निष्क्रयेण Kadda mama samanini kada dasunisam iminaga bakkino barga sarikira. अभय दारिद्र्येण विभूतेन वत्स्नेहानुगतेन च अद्य रात्रौ मया भीरु वदार्थे साहसां कृतम् Pasana se aki sahasa kamadaye unovyaniya. सविला इथे कल्ला वत्तस्य कारणेन ओहं पि समझे गणिखितम् किं शरीरं छादितं च पण्डिते साहसि श्रीः प्रतिवसति सविला अखंडितो छादितोसि तानु खुते मम कारणातो साहसं करन्ति न अत्यन्त विरुद्धम् आचरितम् इदं अलङ्करणम् ताभणैः कुतो देशो मदनिके किं तवानेन गृह्यताम् जयिमे पच्छां न गच्छसि तां किं निमित्तं मम निक्किनासि अयि प्रभाते मया श्रुतं श्रेष्ठि चत्वरे यथा सातवाहस्य चारुदत्तसि अम्मो सविला मदनिके समास्वसि साहसिया ना तो खुदे मम कारणातो कच्चम करते न वावदेव परिखदोवा मदनिके भीते सुप्तेन शर्गिलकप्रहरति तन्मया न कश्चित् व्यापारिको नापि परीक्षत Amahe tachu जीविदमे. सविला एसो अलंकाराओ अजय केराओ तथा किं तथा किम सचतसा अजस हत्थे विनिखितो
किमर्थम् एवं भैया कष्टमेव मदन्ते किमिदानीं युक्तम् सविल्ला जै मम वाणं शृणुयाति तस्य जेव महानुभवस्य पण्डितजादैः तथापि नीतिविरुद्धं एतत् अन्य उपायः चिन्त्यताम् सोमवरोवाव Koku avarovao, viseli. सा च तस्य जेव अजय भव्या केराव अजय वही एवं कृते किं भवति तुमं दाव अछोरोसि अजय अरिणो सकमलंकारम अजय उपगतं बोधि एवं भवतु Savu madanje savu, abuji saidiyamantidam. सविल्ला तेन हि तुमं इमस्मिन् कामदेवगेहे मुहूर्तं चित्ता जाव अजय तुहागमनं निवेदयामि अजय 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 Hanji, अजय एषो को चारुदत्तस्य संसदे वामनः Hanji, tasya keramti kadam tumam janasi. अजय जन्मकेरं न जानामि Jujjari, pavisadu. जानो अजयवती सविल्ला पविसदु स्वस्ति भवत्यै Ajat bandami, upavisadu ajjo. सार्तवाहस्त्वां विज्ञापयति चाचरत्वा गृहस्य दूरक्षामिदं भाण्डं प्रगृह्यताम् Mama vidava sandesam tahim ajjunedu. कः प्रति सन्देशः Padichadu ajjo madanyam. भवति न खल्ववगच्छामि Aham avagachami. कथमिव Aham ajjacharudattena vanida. Jo imam alankaram samapaisadi. Tasapue madanya dadavva. Ta suggeva dei deditti ebbam ajjena nagaccidavam. ये विज्ञातोऽहं मन्मया साधु आर्य चारुदत्त साधु Koita pavanyo? Hanje, sudita mamma carei. Dinnasi, aruha pavanam, sumaresimam. परिचितमय अजा Sampadam tumam jeva vandanya sambutta. Ta, gaccia. Aruha pavahanam, sumaresimam. अजय स्वस्ति भवत्यै मदनिके सुदृष्ट क्रियतामेष शिरसा वन्यतां जला यत्र ते दुर्लभां प्राप्तं वरुषब्धावगुन्तनम् आर्ये दिष्टा वादसे आर्य चारुदात्तस्य सखाशा ब्राह्मण आगता Aho, ramaniya da acce divasassa. Ta hanje sadram paviselinam. यार आर्य अश्नपायति स्वागतं ते भवतु कुत्र युष्माकम् आर्य आर्य अवनाम यद्दिष्टिभाषार्य स्वस्ति भवत्यै Aye, Vaidreya, swagatam. Idam asanam atru pavishata. उपविशतु भवति Api kushalam masargavah putrasya. भवति कुशलम् Arya Maitreya, kimagaman prayojanam. शृणोति भवति तत्र वंश्चारुदत्त शीर्षेन्दुलिं कृत्वा भवतीं विज्ञापयति Kim anyapayati. मया तत् सुवर्णभाण्डं विश्रामभाग आत्मीयमिति कुत्र गता इति स च सभी को राजवार्ताहरे आर्ये दिष्टा वादसे
आर्या दूता खारा संवृत्ता कदम चुरेन वाहिदम्पि सुन्दिरादै जुदे हारिदन्ति वनादि अतो जेव कमियदि नातु भवतेकं सुवर्णभाण्डम् किं न सिमि तमलङ्कारम् अथवा न दाव किं नगृह्णासि भवतेकं रत्नावलीम् मित्तेया कथं नागिनि समरणावलिम् किं भवति तत्र गत्वा गृहीष्यति कथं जीवकुसुमादोभिः सहारपादवादुमरन्दबिन्दौ अनुसरन्ति अज विनदेहितं जुदियारं मम बाणेन अज चारुदत्तम् अहं पीपदोसे अजं वेक्कितुम् आच्छामीति किमन्यत् तत्र गत्वा गृहीष्यति भवति मनामि विवर्ततमस्मात् गणिकप्रसङ्गादिके हञ्जे केन एतमलङ्कारान् चारुदत्तम् अभिरान्तुं गच्छामः आर्ये भाषा अनामतीय खारा दुर्दीनम् उदयन्तु नाम मेघात् भवतु निशा वर्षमविरतं पततु गणयामि नैव सर्वं दयिताभिमुखेन हृदयेन हारं भगिन्य लहुम् आच्छ प्रविशतु भवति अयि जुद्यारा अविसुहोदे पदोसु अये प्रिये वसन्तसेना प्राप्ता अयि प्रिये सदा प्रदोषो मम याति जग्रतः सदा च मे नेष्टसतो निषगिष्ठः त्वया एतस्य विशाललोचने ममाद्य शोक आद्य अदा मतस्य अत्र तत् स्वागतं भवत्यै अत्र इदम् आसनम् उपविश्यताम् अत्र इदमासनम् उपविशतु भवति भोयस्य पृच्छामि तावत् तत्र किमपि एवं क्रियताम् अतः किं निमित्तं पुनरीदृशे प्रनष्टचन्द्रलोके दुर्दिनान्धकार आगतः भवति आर्ये जुजुको ब्राह्मणा नम्युनोति बनागे ऐसा खावार्या एवं प्रसमागता किया थाशा रात्र आवार्या मूल्यमिति भोयस्य फणितमया यथाल्पमूल्य रत्नावलिं बहुमूल्यं सुवर्णभाण्ड न परिदुष्टापरं याचितुमागता सा खावार्या एवमेति बाणिवा तुता हारिता सा च सब्बीको राजा वातारि न श्नायते गाता इति भवति मन्दिरमेव मन्त्र्यते यावत्सो ज्ञायते तावदेदमेव गृह्णा आद्यो ज्ञायते तात् किं थास्य कुर्वन्ते भवति शिल्पकुशलतया नातिदृष्टम् आर्या वञ्चितोऽसि दिष्टा तदेवेदं सुवर्णभाण्डम् भोयस्य तमेव वेदं सुवर्णभाण्डं यदस्माकं गृहे चौरेण कृतम् वयस्य योऽस्माभिश्चिन्तितो व्याजा कर्तुं न्यासा प्रतिक्रिया स एव प्रस्तुतोऽस्माकं किं न सत्यं विदम्बना भोयस्य सत्यं सोऽपि ब्रह्मण्येन प्रियं न प्रियं भोयस्य पृच्छामि ननु कृतम् इदं समसाधितमिति को दोषः किमिदं कथ्यते किं वायं बाह्यः
किं सत्यं तदेवेदं सुवर्णबन्धम् आर्या अथ किम्? चेटी भवते हैवं सप्तव्यम् आर्या मत्रया अतिमात्रमिदानीं जुजुम् अमानं दार्शयसि। भोवैसा इज खलन बसार्यन इव सुखोपविष्टम क्षणं पुनरपि विस्तारिवाणि धाराभिः प्रविष्टपर्जन्यः सम्यक् आह भवान् मेघगम्भीरतरं ददत्वं समानसादात् स्मरतीति ताम्रे संस्पर्शरोमाञ्चितजातरागं कदम्बपुष्पत्वमुपायति गात्रम् अट्टासपुत्रदुर्दिना अनार्या इदानीमसि त्वम् अत्र भवती विविधाभीषसि वयस्य नार्हसि उपलब्धुम् वर्षशतम् अस्तु दुर्दिनम् अविरतधारं शतहृदा स्फुरतु अस्मद्विदा दुर्लभया यदहं प्रिय परिष्वाक्तः नदी अभ्यन्तरमेव प्रविशामः भवतु प्रविश्य पुष्पबुद्धियास्यामि। युधिष्ठिरार्य प्रभातं सम्पृक्ता। कथं प्रतिजीवपदं समुत्तम् अस्माकं यथा प्रभातम् आर्याय मुनिरात्रेव हञ्जे कयं पूर्णतुम्हानं जुर्यारो आर्ये वनमादकं समद्दिश्य पुष्पखालोदकं जुम् अदानं गाता आर्य चरुदातः किं समदिश्य युजाय रात्रप्रवाणं वास्तिन्थासेन गच्छातुति हञ्जे कहीं मैं गन्तव्यम् आर्ये यत्र चरुदातः हञ्जे सुत्तुननि जाहि दोरादिये ता अज्जपचकं तकिसं हञ्जे किं पविता अहम् इह बन्तर चतुस्सालम् नाघावनम् अभियाथार काचुशालकं सावजानस्यापि हार्यान प्रविष्टा अभिसन्तपदि चारुदत्तास्तु पर्यन्तं संप्राप्स्याति कदा यादार्य गमिष्याति अदो मय पदमं सन्तपिदावम् हञ्जे गेन एदं रणावलिं मम भगिन्याय अज्जदूदाय गाद्वा समप्येति बलिदावं च अहम् अज्जचारुदत्तस्य सिरि गुणनिश्चिदा दासी तदा तुम्हानन्ति ता एसज्जेव तुव अभ्यन्तर बहु दूरानावलि आर्ये कोपिष्याति चरुदाता आर्याय भावा गच्छ न कुपिसरि यादार्य अश्नपायति आर्ये बाणति दूता आर्य पुत्रेण यस्माकं पश्चादि मुद्रा न श्रुता ममेवं गहितम् आर्य पुत्रा चक्रं माम् अस्माकं वसेसन्ति जानति बुद्धि एही वचन साडी आरे खिलाफ Nadanie, कि मामा दाय मत या सत्याय तन जे बसवाना जाती जाद कुदो मान सुवर्ण बगाहारू तादसे कुणो वीरितीय सुवर्ण साडी आये किलिससी ता जाव विनोदेमीनम अच्छा वसंत सेनाय समीप सप्पिस अजय
Radani sadam de. Kasuna madaro. Analanki da sariro. Chandam ho anand teknologia. එසුකු අජ චාරු දත්තස්ස පුතු රෝහසීනුර. Ehi puta, Alinga! Anucci da manina qui non ruba. ඊළඟ තකේලු. ඒ දින අජ චාරු දත්තෝ අත්තා. Ada, chi mi vita mesurori? ඒ දින පරිවේසි ගහ වයි දාරා කේලියාය සුවර්ණ සාඩියාය කීලද තීරා සාණීදා තදෝ මයා මටිය සාඩියාය කරුවා දෙන තදෝ නාදි රදණියේ කිම් මම එදාය මටිය සාඩියාය සුවර්ණ සාඩියාය දෙහිති Hati. Ay, pinama. Parece un pattese da padi. Bavam canta, pokkara batta fadika giona bintu sari senim. Kila situman. Puruse subhadei. Jada, maroda, subhanna sadie kili sassi. නනියේ කාසා Vidu no di gunanici da dasi. ජාද අජාදී ජනනී බෝධි නනියේ අලියම් තුමා බනාසි තාය මහාන වාද්‍යජනානි තකි සාලම් කිරා Jada, mukhena muhena. Adi karunam mantesi. E sadanim, janani sambutta. Gena idam alankaram, suvanna saadyam, gadavehi. ආවෙහි නගරිසම් Rata-si tomam. Jada, narodissam, caccia, kila. Ta, gena idam alankaram, suvanna sadyam karehi. Ladanies. Ivedehi ajja ayava santa shenai. Aviam pakka dware shatam pavahana chistari. अजय ऐसो वडमाळो विणविधि पखद्वारे सज्जं पवहणंति Anje cittadumutam java aham atanam pasadi. वडमाळा चिट्ठमुहूर्तं जाव अजा अत्तानां प्रसादे Anje, uvanehi me pasanam, atanam pasadisam. Hi ho. Maivi jana thalike vishmali de. Tajava geni apsati. Ide nasal arju kadwa baila. Kodu pabahanina jeva kadagadin kalisha. Da Shara Shantanina Tabala Avahan Genya Upakaram Jinu Janam Tulidam Ahacheti
고두 다힘제바 같잖아. 하나, 빨리. 다음. 다음에 유대 맞게. 진단이 맵다 가야이셩. 네, 오셔라. 김바나라? 이씨 바바 해네, 가시키네 바바네. 이씨 바바 해네, 나 샤라 샴타네 케네 바바네. 나 신경 못 샤라다. 김바나라? 무후땀 짙다. 봐봐라. 자카파라 같은 대기이지. 호호호. 하게 나 살아서 저렇게 추래. 하게 자카파라 같은 다이섬. 호호호. 하다가 이 아기 다바시 모두 이런 카레기. 이런 것처럼 루카바디아의 파크도 아래 잡이. 이제 니 아래네. 아니, 내니 싹다 스트리한테 다아가탐 스파바남. 한제 가차. 두바라기 메히안. 아데세 바카도안. 에서 아리야. 한제 비사마 tuman. 야라 아리야 아시나 봐야지. Che puradi, dainam loanam. Adaba, charuda tassageva, dansina manimitam, mamaja issadi. 오 샤리라 마이 샤라. 좀 있어. 바리게 바바리. 아두가 자카파리 바티나에 바리스탄 타사 바리게 바바하네 바리바시니 모두 금션 잘하거라 너라 잘하 오 그래 봐 वर्धमानो मंदिरे आगदया वसंत सेने भवदव्यम प्रियम न प्रियम तासुत्र किम चिरैतोसि अजमिते माखुप्पा जनथाली के विश्वमाली देती अथवा कदाकरिंग थालते चिलाय नी हाँ वर्धमानका प्रवाहनम परिवर्तय मैत्रेय वसंत सेनाम अवतारय किम निरेन बधोस्य पालये स्वायन वयस्य अलम परिहासेन वसंत सेना कमेशा
Vayasya alam parihasena. Na kalam apekshate sneha. Vayasya. Koyam. Karikarasama bahu simha pinotam saha. Pamsu tara divakshas tamra loyatakshaha. Tataf ko bhavan. Shanakato prakriti gopala ayumosu. Kim ghoshad aniya yosau palakena rajnya badaha. Atakim? Vardhamanaka charanam nigadam apanaya. Bhavatu. Snehamayani Drittarani Dittani. Sangat Jaspanina Dani Esobi Mukta. Vayam Sampratam Rajashyama. Dikshantam. Sake Chadu Ditta. Ahamapi Pranayenedu. Vivahanam Alugaha. Prakshantavyam. Vayasya mama alam kritosmi. Svayam graham pranayena bhavata. Abhyanagyato Bhavata Grantanechami. Gamyatam. तत् यावत् सुखोपगम्य मानम उद्यानं पश्यति भवान् शालं पश्यतु वासुके Bave, pecca, accusami mam. किं ब्रवीति Uvashaketti mam bhanadi, ke haggena, avide. न बुद्धो पासक इति भवन्तं स्तवति Chista tuma. Shampadang, hadakkena shah shampadaleni. येन सार्धं Hadakkena shah. अन्त नगत Attaka, pustaka. Hadakke, putake. Da, kime dena, chista du, ado, gacchadu. Mavi, chista du. Mavi gacchadu. Bhave, shampadali dammaye, hadakkena shah. किं ब्रवीति Mavi chistadu, mavi gacchadu, mavi ushishadu, mavi nishishadu. Ida jeva jatti padya, maledu. भवतु भवतु मुच्यतां गच्छतु किं मुच्यतां गच्छतु Ta, dushtashamanaka, mabaini madina. Eke puppakalandaka jinnujjane, dinne, jahin. Shunahaka, Hyala, Paniam Pianti. Hagevi, Pavala Pulishe Manushe, Nanhami. Tahintuman, Pukhaliniye. Ulana Kulutta Jusha Shuanain, Dusha Gandiain, Chivalain, Pakaleshi. Da, Ekapahaliam Kaleni. किं अनेन ताडितेन तपस्विना मुच्यतां गच्छतु Ale, Kimbanadi. स्तौति भवन्तं Tunu, Uno Vitunu.
भाभी भाभी आगे देखो आने पुस्तिका क्या आगे देख Ataim. पवने भी आगे दे Ataim. गुना भी आगे दे Ataim. तुम भी आगे दे Hampi akan deh. Ataim. ता तभी ये पवनम भाभी भाभी एवं भवतु प्रवहणपेक्षा भाभी भाभी लक्ष्मी छोले वा बड़ी मछली जाए लक्ष्मी दो उबेरी मुशी आता छोले दा उबेरी कज्जे प्रथम स्त्री पुष्टिका तारा जीरा जीवेशी Jadi Ataim. Pabahana vipajyasena agada saranagadami. भवतु एनं वत्सयामि नानेली मातः राक्षसी मात्र प्रतिपश्यति सत्यं भाभी भाभी जाए लक्ष्मी बड़ी मछली दो कीशा तुम मुशेरी आता छोले दा कीशा तुम बाकी दे किम् अनेन निरूपितेन भवतु यदि पद्भ्यामेव नगरीम् उज्जयिनीं प्रविशाव तर्हि को दोषः स्यात् एवं किने की होली अस्माकं व्यायामसेवितो दूर्याणां च परिश्रमः परिहृतो भवति बोधु ता तारा जीरा ने पवना अथवा कीर्तनं चित्ता देवदानं बंहनानं च चलनेन गच्छामि नहीं नहीं पवहनमहिलोहिया गच्छामि येन दूलदोमं वेक्ष्य भणिष्यन्ति एषे लाह्यशाले भष्टालके गच्छति दुष्करं विषम औषधि कर्तुं भवतु एवं तावत् काणेली माता एषा वसन्तसेना भवन्तम् अभिसारयितुम् आगता Santam padam, santam padam. भावे भावे मां परवरपुरीशां मनुष्यं वासुदेवकम् अथ किम् ता पुवाहिलीशमाशादिना तस्मिन् काले श्यामय लोशाय सम्पदं पारेषु पर्या पशरिणि साधु अभिहितं साधु ता एषे परेषु परेणि अतिके अंबिके शृणुमा विन्नत्ति एषे प्रणामि चलनेषु विशालनेत्ते हस्ताञ्जलिं दशणके तव शुद्धदन्ति किं तं मये अवखिदं मदनातुलेन खम्मिदासि वरगाति तवां हि दास्ये Avevi anaggiamantesi. जे चुम्बिदे अम्बिकमादुकेहं गदेन देवाण विचेपणामम् अज्जाविते पादतलेन मुन्दे वणेश्यालेन जधामुदङ्गे तव कहीं ऐसा तुए समाचारिदा Puस्तके गामशाहे बुद्धिलामध्ये तदो शौगतस्य दुःखमार्गाय पवहनं थाग्या तहिं जेव उदय जाव शतपरिवर्त्याय देवी ताव एषा पवहनविभज्य सेना अनुरेति इति ततमे खदं पवहन विभज्या सेनागद नमाहि शालिदो ओदलकेलकादु पवहनादु अत्तलकेलकायंगोणाय महेशि नंदलिद्द चालु अत्तकांगि गुहेशि ओदल गब्बदाशि ओदल Tam aggiacciano da tamai saresi. Ti jam sacciam alankidani iminaba anena. Sampadam jambodu tambodu. जे तस्मिन् काले लोषगिं सन्दुःखिते
देहि दे दशनहुप्पलमण्डलेहिं हस्ते हि चारुशरटादनलं पडेहि कट्टामि देवलतनुं नियानकादो गात्केशेषु वालिदैरं विजहाजडाओ। काणेली माता अग्राह्या मूर्धजे श्वेता स्त्रियो गुणसमन्विता नलता पल्लवच्छेदम् अर्हन्त्युपवनोद्भवा तत्तिष्ठत्वम् अहमेव एनाम् अवतारयामि भवति वसन्तसेने अवतीर्यताम्। तस्मिन् काले लोचगीषन्धुःखिदे शम्पदं पादपहालेनानेन पज्जलिते एवं भवतु। जदिच्छशीलं वदशाविशालं पावालंशुतश देहि जुक्तम् महिषाविखादुं तव तुष्टिकादुं चुहु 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 चुहुति ततः किं तदो मम प्रियांकले बाणं करोमि वर्जयित्वा तु अकार्यम् अकझागन देवी नाथी लाखही कावी नाथी तर्हि उच्यताम् एदं वशान्तसेन्यां मलेहि बालां स्त्रियं च नगरस्य विभूषणं च वेश्यामवेशसदृशप्रणयोपचाराम् एनाम् अनागसमहं यदि घातयामि केनोडुपेन परलोकनदीं तरिष्ये। अरे अदो वदन्तो वालिया मलेहि मूर्ख अपदस्तोसि अले धम्म भीलु ऐसे बुद्ध कोले ता थावला अंचेडम अंडीम बुद्धका थावला चेडा शोभन खादुआइन दाइशम शोभन पीडिकंदे दाइशम शवमुचिष्टंदे दाइशम शवच्चेदानं महत्तलकं कलैशं हुविष्यं ता मणिमानं भक्तिके शब्दं करीमे बच्चा अकच्चम अकझागन देवी नथी नादु बस्ति एदं वचंत केनियम मलेहि इदो बस्ति यो माये अन्ना जेना अज्जा और बाहर विपचा सेना आदिना अले चेरे सभाविन बहवामि शिबिर बस्ति के कच्चन नाखरिया बामी कोक तुमा अत्तनो चेरे भाव्य कस्य भाषी पल्लो अश्शा अले न मालिशी बस्ति के अकच्चन कलिशम जेनम हिबगदाशे विनिमिदे भगते अदोषे हिम अहियम चरकीरिशम जेना खज्जम भरिहलामि अरे चेरे गच्छ तुमा गच्छ ए ओवये शरीरम ए अन्ते विशन्ते चिष्टा गच्छ बस्ति के अनवे अजुए एटिके विहावे Professor Nagatamchi. Cera. Voto. Jampadam. Marashim. मना कृत एव व्यापादयिष्यसि जाल्मा बद्दलके मलेहि तुमपि गच्छ तुमपि गच्छ गच्छामि चिरङ्गेन हि पुनोपि गच्छ एषा अस्ते नैकेन चित्तनु सत्यं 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 गच्छ गच्छामि मयि गते एष नृशंसो हन्यादेनां
तद् अपबाधितशरीर पश्यामि अस्य चिकीर्षितम्। बोल मालय अथवा येषे कवडकावडिके ब्रह्मणे बुद्धकोले कदावि वो वलिदशलीले ह्याले गडिया उलुगुलिङ्कलेदि एतस्य वञ्चनानिमित्तम् एवं कलेमि। वाशु वाशु पशीद पशीद अये कामी समृद्ध हन्त निर्वृतोऽस्मि भवतु गच्छामि। शोभन् अन्देमि प्रियं वदेमि पडेमि शीशेन च वेष्टनेन तथा मन्येच्छसि शुद्धदन्ती किंशेव अंकाष्टम आमनुष्या। को इत्थ सन्देहो यत्नेन सेवितव्य पुरुषकुलशीलवन्तरिद्रोऽपि शोभाहिपनस्त्रीणां सदृशजनसमाश्रया कामः अभि आ सा आरकादवं सेर्य नापलासपादवम् अङ्गीकरिष्य कथम् एषे चलत्ते शहालपावरे करे हगे पलाशे किंशु खेवि न करे आज्यवितन्दलितशक्तवाह पित्तकंशु मलेषि यागदज्जेव किञ्चिन सुमरियम् अद्य देह्यगदं तुमंपि संजेव मोडेमि चिष्टनं चिष्टवशन्तशेणिये Bana, tu nuovi bana, salahanya mi dai makarati. Paritadu daliddashattavaha puttake tumam. Paritadi jadi mampekari. Ate, kainsi, aja charu datta, isu puruso, asampurna manoradho jeva, ta uddamakkanda isam. Adda bhava santasena uddamakkanda tilachanyam kuedam. Namo aja charu dattassa. Mala, kabadashi, mala. इच्छन्तं मम नेच्छदिति गण्या लोषेण मे मालिदा शून्ये पुप्फकलन्दकेति सहसा पाशेण उत्ताहिदा सेवा वाञ्छितभादुके मम पिदा मा देवशादोपदी येषे पेखदिनेरिशं ववशिदं बुद्धः शूलत्तणम्। ओ आचरि भावेति संपदम् ओ वल्या चिष्टामि। अनुनीतो मया स्थावरकश्चेतः तद् यावत् काणेनि मातरं पश्यामि। अये किमेतत् मार्गे पादपः निपतितः। अये पापपादप तव च पतनात् स्त्रीवधदर्शनेन अतीव पातिता वयम्। अनिमित्तमेतत् वसन्तसेनां प्रति शङ्कितं मे मनः। देवता स्वस्ति करिष्यन्ति भवतु। आगच्छ चेटा। काणेली मातः अनुनीतो मया स्थावरकश्चेतः। भावे सानन्दे जये तवाविषादम् मदीयं व्यासम् उपनय। कीदृशेन न स्मरसि वसन्तसेन? कदा क्व भावस्य जेव पृष्ठतु न गता खलु सा तया दिशा। भावे कथमाये दिशेगते? अहं पूर्वया दिशा। एषा दक्षिणाय। अहं दक्षिणाय। एषा उत्तराय।
अत्याकुलं कथयसि न शुध्यति मे अन्तरात्मा तत् कथय सत्यं किं कृतम्? भावे भावे संठावेहिह्यहम् एषा मयि मालिदा। सत्यं त्वया व्यापादिता? न ममाने न परिताहि ता पेखा लास्यशारशंठानाः पूर्व शूलथनम्। हतोऽस्मि मन्दभाग्यः। वलदे भावे ससुतो भाग्ये विच्छाय भवहनम् अनन्तेन मय्ये पया मरिता। कथं वसन्तहीन मार्यं मं दूष्य पलाहि। हग्गे अनाधे जादे। मूर्ख अपदस्तोऽसि। अथं च अंजेमि शुवन्न अंजे कहालनंजेमि च बोधि अंजे जैसे विशत्थान कुलाक्कमे में श्यामानय हो मनुष्याणम्। धिक् तवैवास्तु। शान्तं भव। अप्रीतिर्भवतु विमुच्यतां हि हासो धिक् प्रीतिं परिभवकारि कामनार्याम् मा भूत्स त्वयि मम संगतं कदाचित् आच्छिन्नं धनुरिव निर्गुणं त्यजामि। अरे उखरिणीय कीरे मा तिष्ठजाल्म। अरे किमाहि ता गच्छतु मां गच्छ। गच्छामि न युक्तम् अवस्थातुं गच्छामि। निधानं गच्छ। अरे हवला चीना ईर्ष्य मैं करे दृष्टिके महन्ते अक्कज्जे करे। ए किंबनाशी मयं तेक जेकरेति ता गेन्ह्य एलम अलंकरणं मय दिन्नम जेतिके वेले अलंकलेमि तेतिकं वेलं मम अन्नं तव। दृष्टिके एते तिके सोहन्ति मम किमितिहि। ले चेडे तुमां भी गच्छा ता अत्तनकेलकाय पाश्चाद बालज्ञ पदोलिकाय गद्वा चिष्टा अग्गे आच्छामि। जम्भष्टिके अनवेदि। यथा सत्यखण्डेव भावे अभावम् भावलाञ्चेदपि अत्तनकेलकाय पाशाद बालज्ञ पदोलिकाय गद्वा निगुड पूलिदं गद्वा था वैश्यम् एवं मन्ते लक्ष्ये होतु ता गच्छामि। अथवा एषा सत्यखण्डेव मालिदा आदौ पुनोवि मालय्यम्। कथं सुमला एदेन पावालकेन पश्चादेमिनं नामंकी देशे केवी अज्य पुलिशे मनुष्ये पच्चहि जानादि नाही एदेन वादनी पुंगिदेन शून्य पक्षपुडेन पश्चादेमि। संपदम् अह्यानमण्डपं गत्वा ववहालं निहाय्य येन दलितचारुदत्ताकेन अत्तनकेलकं पुप्पकलन्दकजिन्नुज्जानम् अर्थकालनादो एषा वशिन्तशीर्ण्या मालिदा
चारुदत्त विनाशाय कलेमि कवडं नवं नलिनीये विशुद्धाय पशुघातं वदालुनं बोधु गच्छामि। Oh, ini madali untuk disuka batta sampai pasal Aisyah. Oh, nama lain udah. Namo Buddhaya. Sudah kalah muslim. Bicara ni kalah. Ah, tu dia. Oh, oh, oh. Aisyah. Oh. Anche Kotunam. Utero Buruvashi. Edashin bihale, Mama Dama Bahini Chittadi. Ubiyolakna. Edashin Yamishan Kehani. Ila Monile, Tunda Monile, Chittara Monile, Chitta Monile. खनेन गंधी खड़जूलकों में खनेन बाला खनकुंतलेवा खनेन मुखे खन उद्धचूड़े चित्ते विचित्ते हगे लाशाले ता काश्यइदं किविना चेष्टिदं पाडै Shumalidamai Edasha Dalidda Chaluda Tasha Edam Kivina Cheshidam Parasham Dalide Kushe Tasha Shavangevasham Bhaviyani Ta Ahyana Mandanam Gadwa Liha Vavahalan Lihaisham Jena Dalidda Chaluda Takena Vashanta Shena Malida. Bodu, ta ahyana mandanam gacchami. Edam tam ahyana mandanam ta eta pavishami. Upavishami. Hagge kahin vavishami jahin melodi tahin vavishami eta vavishami na eta vavishami Na, это вовища. Dvan karyarti Adhim tat karyam katya kanne kajjan karaisha. Evam vaddaki malakappamana hakule hage jadi. La shashule mama pida La tadashaho ijamada La shiale hage Mamavi bahini vadila sarvam nyayate
किङ्कुलिरुपदिष्टेन शीलमेवात्र कारणम् भवन्ति नितरं स्फीता सुक्षेत्रे कटिकीद्रुमा तत्कार्यमुच्यते भणिष्यामि अविलधारणहिमे किमपि कलयिष्यति तेन बहिनीवदिना परितुष्टेन मम लक्षितुं कीलितुं शव्वुज्जानानं पवले पुप्पकलन्दकजिन्नुज्जाने दिन्ने तहिं वेक्षितुमनुज्यहं शोधावेदुं शुष्टावेदुं शूणावेदुं लुणावेदुं गच्छामि देवज्योयेन पेखामि न पेखामि वा इच्छया शरीरं निवदितम् ज्ञायते खास्त्रीरुत्पन्नेति हं हो अयन भोय न जानामि तं तादिशिं लानशतभूषणीया कञ्चनशतभूषणीयं येन विकुपुत्तेन अत्तनकेलकं पुप्पकलन्दकजिन्नुज्जानं पविष्य अर्थवत्तस्य कालनादो वशान्तशेना मालिदा नमये अहो नगररक्षणं प्रभारः भोः श्रेष्ठी कायस्थ मया इति व्यवहारपरं प्रथमम् अभिलिखितम् जब अज्जो अनवेदी अज्ज लिहितम् हिमादिके उत्तरान्तेन व्या पाशा पिण्डालकेन अत्तन् अत्ता निर्नाशितो ता एवं भूतो हं हो भूया भणामि मये दिट्टा किं कोलाहलं कलेथ कथं मया ज्ञातं यथा कालनिमित्तं बाहुभाषेण व्यापारिता हं हो अहिरण भोयन शूणाय मोहठाणाय गीवालिकया विषुवन्ने हि आहरणठाणे हि तकेमि जुजुबिबिया हिमादिके पच्चुजीविनि अविदमादिके वसन्तसेनाय दरिद्रा चालुदत्ते काम्या अज्ज चारुदत्तम अवलंबते व्यवहारो एव श्रीनमज्जैः आज्य चालुदत्ता केन सह मम व्यवहारे लियन्तो इति अखला चारुदत्तो नित्तो तिदत्तिदोसो तथापि व्यवहारोऽयं चारुदत्तम् अवलम्बते एवं कथं चारुदत्तोऽप्यस्मभिराह्वयतव्यः अथवा व्यवहारस्थम् आह्वयति भद्राशोदरक गच्छ आरिज्ञा तस्य मे रज्ञा शीलेना च कूलेना च यत् सत्यम् इदम् आह्वानम् अवस्थामभिशङ्कते ज्ञातो नु किं स खलु बन्धना विप्रयुक्तो मार्गगतः एव अभियुक्त इव प्रयामि अथवा किं विचरितेन भद्र शोधनक अधिकारण मण्डपम् एव गच्छामि तावत् प्रविशामि अयं सा चारुदत्तः य एष गुणोन्नतं मुखं मपङ्गविशालनेत्रं नैथदीभाजनमकारणदूषणानं येषु गोषु तुरगेषु तथा नरेषु न ह्याकृतिषु सुदृशं विजहाति वृत्तम् भो अधिकृतेभ्यः स्वस्ति हम हो नियुक्तः
इव कुशलं भवताम् स्वागतम् आर्यस्य भद्राशोधनक आर्यास्त्रस्तनरूपणय एतदासनम् आगदेशि इत्याघात आगदेशि अहो न एव वहाले अहो धम्मेव वहाले जेण आज्य इत्याघाताश्च इदश्च आशनं दीयते आर्यचन्द्र अस्ति भवतो वसन्तसेनया सह सति प्रणयः प्रीतिर्वा लज्जाय भीलुदाएव चालितमर्ये निगूहितुम् श्यामाल्यर्थकानना दाणिङ्गुहदिनतं हि भाष्टके अद्य चारुदत्त नाही अलं न जाये व्यवहारो कुएसो भो अधिकृताः मया कथम् ईदृशं वक्तव्यं यथा गानिका मम मित्रम् इति अथवा यौवनम् अत्र अपरद्याति न चरित्रम् व्यवहारस्य विघ्नोऽयं त्यज लज्जां प्रतीस्थितं ब्रूहि सत्यमलं धैर्यं छलमत्र न गृह्यताम् आर्यचन्द्रदत्त अलं लज्जया व्यवहारस्त्वं पृच्छति केन सह मम व्यवहारः महेशः तवहाले त्वया सह मम व्यवहारः सुदुःसः अलेत्याघात अत्तनकेलकं पुप्पकलन्दकजिन्नुज्ञानम् अविह्य अत्तकालनादो एषा वसन्तसेना मालिदा चम्पडं निगुहेषि असम्बरहर्वसि अलम्ननेन आर्यचन्द्रदत्त ब्रूहि सत्यम् अपि कनका तव मित्रम् एवमेव आर्य वसन्तसेन क्व गृहं गता कथं गदा कदा गदा गच्छन्ति वा केन नु गदा किं प्रचनं गतेति ब्रवीमि अद्य कदेहि गृहं गतेति किम् अन्यत् ब्रवीमि अलेत्याघात अन्तालिशिङ्गाणभूषणीयं वसन्तसेनं माल्या चम्पदं वदसि घलं गदेति आहा असम्पर प्रलापे स्थूलनं चाद्र राजस्य समुद्रस्य च धारणं ग्रहणं चानलस्येव चारुदत्तस्य दूषणं चारुदत्तः खल्वसाव कथमदं कार्यं करिष्यति ले तुमं मालिदा वसन्तसेनिया आशंपदं तुमं एकपहाल्यं कलेमि किं पक्षवादेन व्यवहारं दीहियति अभेहि मूर्ख वेदार्थां प्रकृतस्त्वं वरसि लचते जिह्वा निपतता मध्याह्ने वीक्षसैकं न तव सहसा दृष्टिर्विचलता दीप्ताग्नौ पानिम् अभिथा क्षिपसि सचते क्षपसे दग्धो भवति नो चारुदत्तं छलसि नचते देहं हरति भूः आर्यचन्द्रदत्तः कथं कार्यं करिष्यति आर्यचन्द्रदत्त किम् असौ पद्भ्यां गतः उदप्रवहनानीति ननु मम प्रत्यक्षं न गतः तन्न जाने पद्भ्याम् उत प्रवहनेनेति राजपुरुष
व्यपेशोऽधिकरणद्वारे अश्वस्थिष्ठति तम् एनम् आरुह्य गत्वा पुष्पखण्डोदनोद्यानं दृश्यताम् अस्ति तत्र काचित् व्युत्पन्ना स्त्री लवेति Chàng A Châu on là vậy đi. Kadendwejanidam itya kalevaranti. Salvasi say him, Kesa Hatapani Pade him, over Kidamai. Aho dikvaishamya loka vyavaharasya arya chadadatta satyamabhidhiyatam Dushtatma paraguna matsari manusho tadgrahyam bhavati na tadvicharaniyam. Hang ho ahirana bhoya kimbakhavadena vavahalam bekada edena vashantashena malida edena shanshaye chinne va shunedu vashtaraka edasya dalita shattavaha buttakasya shalile dande dhaliyadu Shodhanaka Yataha rashtriyaha Boho Rajapurushaha Grihyatam ayam chadadattaha Dhammaye dasya attano shalisham Sampadam gacchami Shodhanaka Chandalana Diyatamadesha Gimna kala akarana navavahabanda nayana nikuna. Ajay Rashisha, Jayana Shura, Lode Kusalamna. Ochala raja, ochala. Ajay Charitatta, Acha. Nayana salila siktam pam shurukshiketangam pitravana sumanobir veshtitam me shariram Virasame haratanto raktagandhanunittam Valimeva haripoktum vayasastaskayanti Ochala raja, ochala. Jalada. Bo svajati mahattara ichami aham bhavataha sakashat pratigraham kartum Kim? Amhanam hatado parigram kaleshi. Shantam papam na parikshakari duracharaha palaka eva chandalaha paralokhartam putra mukham drashtum abhyarthaye Evam kaliyadu. Ale bhala, hangamantala veda. Deshe adyachalu karpe putra mukum thekadu. Acha, Acha Jala. Berta Madrumuka, you thought they bought it with me. Abrivasya, Putramayatam Drishtabya. Putra Hamaitreya Bo Kashtam Kim Putraya Prayachami Iyam idam tavat mama cha asti
Putra. Archer. Oh, kashtam. Manchena, Kika, Milakena, Botte, Shakena, Shupena, Gulo, Chamachakena, Buddhamai Attana Ashagi, Shalisha Kulena, Gulo, Danina. Ali Chandala, Villain Veda, Maleta Idam. Jadi tu valashita shayameva maleda. Ali Chandala, Ramarina, Abu Balado. Le, Kaputan Deva Maleta. Sarvam hasya sambhavite. Tan gaccha putramam vraja matu samipam. Kismaige dena kadavam. Maitreya roasenam grahitvaninam vraja. Vayasya svadina jivitasya na yujyate tava prana parityagaha. Ale, tawaka, Rajavarya. Ale tova. Ale, lekam kaleva. Ale, mamma ke liga Rajavarya. Priye vasanta sene. Utane Pavya Sudanchetta. Ek Bakhalena. Maria Turn Trigam Nemha. Jidanatam kalema. Bodu. Evam Galemha. Vasanta sena namko amhei shalu navavadide. Ale, Jividi vasa sadam. Faccio gividami. Ta java idam butam raino janavada gadasya nivedema. Madike. Kira Chaga Badashi Bakijivida. Who can time me banai? Alaisha. Ale nam anhadam idisila anati jena shavavadida tammalyarati. Ta latyashala am jevam anushamha. Vasanta sena kimiyam vidya samagata saiva diva kimitam brahmam manaf pashyati vamanaiva vasanta sena namrat atha saiva. Aggia Charudata, Sajjeva Aham, Baba Jai Karanado, Yam Tuya Sari Siavata, Pavida. Acharyam, Jivadi Vasantasena. Ye vasanta sena tvam Sajjeva Hamandaba. katham vasanta senaiva. Adida Kinedai Kimnida Mavasida Majena. Priye tvam kila maya haveti. Santa Pava, Dena Mira Salina Babadida. I am apika. Dena Najena Babadita, Edina Ajena Jiva Vidamni. Madike. Madike. Chamanta do Vitela Yabandi. Ta. Ashani, Chanam Kam Vajami. Dalita. Ajja Charadate. Vanna Sharanam Palitahi Aja chalu tata muncha Palitahi Ahaha abhayam Sharanagatasya. Partake Ta Jam Dun Kalisham Edam Kalishi Ta Atramo Kalisham Kalish Puno Vidisham Kalisham Data Kimini Tom Hadaki, Jiva. Ale, Kapadashi, Kim Kalishi, Puno Vina Malisham.
balik tayo. Siapa kimmasya pakasirutlita? Tat yadaham bravimi, tat kriyate, kotrasan, satyam satyam. Yadyevam shigram ayam, Kim? Hanyata? nahi, munchetam. Kim artam? Shatru krita paradaha, sharanam upetya padayo patitaha, shastrena nahantavyaha. Evam tati shvabi kadatam, nahi upakaraha tastu kartavyaha. Aho, Australia, Kim Kurmaha Vavatvarya. Tan munchetam. Godu. Imadike. Pachi jividemi. Edo, Ciao. Jada, नीचे ही माँ भी कम करेगी Biami adjautassa amangala kanadu. Dani, avalamba dara. Java aham samihidam kaleni. Ama bir canı bu değilsin bakteriye. Ajami teo dava avalambe. समीहितस्य प्रवृत्तेन ब्राह्मणो अग्रे कर्तव्यः अतः भवत्याः अग्रे भवामि Adam, charitam hidu vehim. Jada, humam jeva, chavata visari tumhanam. Attanam tiloda adanaa. Adikante kimanora hehim. Ajauto nakutumam chavata visari. Aham eva parivasta payami balisham. Amae, achautasta jeva sara sanjo. Kitya, achauto chela eso. Dia, media. आपको हम हमारे साथ जाती अच्छा मजा नहीं ऐसी आपको जेल मांग बजाना चाहे जी Ha preyasi vidyamane koyam katoro vyavastasit ambhojani lochana mudranam kim bhanavanashtam gamite karoti. Achausta, adujeva sa chetane uchiadi. Shrimbo! Ehi Maitreya, ehi! Ehi Maitreya. Oh, samadhana, Uttishta Radhanike, uttishta. Ditya, salini bahinya. Ahuna kushalini samutamhi. Yam. No, yam. Sampadam jiva vidamhi. Ataf param ati priyam asti. Idam astu. Kamschim tu chayati prapurayati va. Kamschit unatim. Kamschit patravidhau karoti chapuna. Kamschit nayati akulan. Anyonyam pratipaksha samhatimimam. Lokastitim bodhayam. Esha kridati kupayantragatika. Nyaya prasakto vidihi. Sandugavo avati vasumati sarva sampanna sasya Sandugavo avati vasumati sarva sampanna sasya Paradanya kalavarshi sakala magatano nandino manduvata Modam dandan mapataha Suntu Santa Srimanta Pantu Prithvi Prashamitari Bhavo Dharmani Shastra Rupa
Thank you.